तथा जो कुर्बान तथा पानी। अब आपके सामने जो सामग्री है उस सामग्री को एक ग्राइंडर कीजिए। गंगे यमुने उसमें जल स्नान कराइए। गंगे यमुने गोदावरी ओम वरुष्योतम हनुमति वरुणि सौ वरुष्य वरुष्य वरुणस्थानम पुनर्गामिनः वरुणस्थान पयस्थानम ओम पया सत्याम पय ओषधि उपयोगितरिक्षे प्रयोगाः परिश्वती पृथा सन्तु मयं मां तदिस्थानं तदिकामो अकार्यसंस्कारणाय सन्तोमुखाकर्षण आयुषं कार्यक्रमस्थानं प्रथम निमित्ते ग्रन्थो अनुपरमा वामा जयक्रम रत्नानि मधुस्थानम् ओम मधुवा तारिकायते मधुनस्तमुदो मधु पातु मधुयोर्संता मधुमां नो वन्तु मधुमां सूर्य माहिर्बालाव पुंसां प्रकरास्थानं पंचम स्थान ओम पंचम सरस्वती पंचम स्थानम पंचम सरस्वती देशे पंचम सुदोदस्थानम ओम रुद्राय प्रकृतये कर्णान्तावाम अवृत्तासिरोधोन्वा दूपं सुम्राम रूपाणि दीपं सुम्राम दीपानि नैवेद्यं सुम्राम नैवेद्यानि वृक्षां सुम्राम वृक्षान्ति सुन्दरं सर्वे परिपूर्णतां पूर्णतां चैतन्यं अथास्थानं सकृते कल्याणं मम देहे मम प्राणे मम चिन्ते अचिन्त्ये सा पुरुषां सा सुगुणसत्यम् इदमर्थं वो ज्योति पूर्व आत्मस्वरूपं सा ब्रह्मस्वरूपं स्वरूपं मम शरीरे हृदये सार्थं पुरुषत्वं संपदे। अब आगे क्रम में मैं गुरु स्थापन कर रहा हूँ। आपके शरीर में गुरु स्थापन हो शास्त्र विधान से मैं उसको कर रहा हूँ। सन्यासियों में तो ये परिपाटी है कि वे दाहिने हाथ में नारियल लेकर के और जहाँ जहाँ मैं अंगों को कहता हूँ उन अंगों को स्पर्श करते हैं नारियल के माध्यम से। यदि आपके पास नारियल है तो नारियल से अपने शरीर के अंगों को स्पर्श करें और नारियल नहीं है तो पांचों उंगलियों के माध्यम से शरीर को स्पर्श कर सकते हैं। एक आपकी नारियल खत्म है और मैं बोलूंगा जहाँ मैं अपने शरीर को स्पर्श करूँ वहाँ अपने नारियल से अपने शरीर को स्पर्श करूँ। तत्रातु पूर्वं सा ब्रह्मस्वरूपं सा चिन्तयामि यथा गुरुवे ज्ञान बुद्धि चेतना सां पुरुषां ब्रह्मणं सैत्रते कल्याणं तां साक्षि रूपेण सा चिन्तयामि मम पूर्वाधान्ते मम स्थापयामि मम तत्रातु पुरुषामता अनुपूर्वा सा चिन्तयामि कल्याणत्वं दीदृश्यां सा दिव्य ज्योति पदार्थार्थं सा ब्रह्मांड सा सत्यरूपेण सा बाल्य दागे सा गुरु स्थापयामि नमः। तथा एकमान द्विजातपांति शून्यो उपदाम आत्मस्मिन् नजथा आत्मानो निवेशन संचा एनेन सिद्धातेनादेवो यारिसंसं सूर्यरूपेण सा गुरुवै सा दक्षिण नेत्रे दाहिनी आंख दाहिनी तां पुरुषं स्थापयन् नमः। अब बाईं आंख तां सिंधो तां पूर्वात्मन इमं देवासु क्रियाय इमं मुख्य पुरुषेको नीलांज पुष्माकं ब्राह्मणानुराजा स्वां नेत्रे स्थापयामि गुरुरूपेण सा गुरुवै गुरुरूपेण स्थापयामि मा तथा नासिका नास्क एतस्मात् सा चिन्तयामि तथा घ्राणरूपेण सा चिन्तयामि तथा सत्य कल्याण स्वां पुरुषां सा बीजो घ्राणरूपेण मम नासिका स्थापयामि मा मुखे सरस्वत्यो पूर्णं सा चिन्तयामि वाक् शक्तिरूपेण प्राप्त चिन्तयामि अथात्मकल्याणां दीदृश्यां दीर्घो स चिन्तयामि मुखे तां पुरुषां स्थापयामि मां मुखे तां जीवायां चरण पर पुरुषात्मानं गुरुर्वै ब्रह्मा विष्णुस्वरूपम् अथात्मानं गुरुर्वै सरस्वती स्वरूपम् अवायां मम जीवायां स्थापयामि नमः। प्राणस्वरूपं गुरुर्वै मम वक्षस्थले सीने पर तामसं स्थापयामि तं पुरुषां पूजयामि एतस्मान् सा कल्याणत्वां दीदृशौ स्वचिन्तयो तां पुरुषां विचिन्त्य ता रूपेण स्थापयामि नमः। अन्नपूर्णा रूपेण मम उदरे स्थापयामि पेट पर सा कल्याणत्वां दीर्घो सा गुरुर्वै। अन्नपूर्णारूपेण सा एतस्मान् सा बीजा अतः पांसत्ते कल्याणता पुरुषां तां अन्नपूर्णारूपेण स्थापयामि नाशं नाभु सा नाभिने एतस्मात् ब्रह्मस्वरूपं साधिष्यामि। तत्त्वमसि ज्ञानं प्राप्तानिमित्तं दीक्षां प्राप्तानिमित्तं ज्ञानं चिन्त्यमचिन्त्यं मा पूर्व ब्रह्माण्ड स्वरूपं दर्शय दर्शय साधिष्यमचिन्त्यं गुरुरे उमा नास्तं तं नाभु स्थापयामि मा तथा स्थापयामि पुरुषां तत्मानं जगते कल्याण स्वामी कामदेव रूपे सा पुरुषां मा गुरु रूपेण स्थापयामि मा जंगायां तां पुरुषां तथा गो जंगां तां यमो यमायत्वा मखायत्वा पूजस्वतां तपसी देवत्वा कविता कुन्ती त्वं यमां जंगे स्थापयामि पादयो वरुण स्थापयामि एवं वरुण रूपेण गुरुम् आवाहयामि तां पुरुषां देवस्य दोनों पैरों पर तद् स्थापयामि मा तथा पृथ्वी रूपेण चरण स्थापयामि स्थापयामि इंद्र रूपेण बाहुभ्यां स्थापयामि मा बाहुभ्यां बलमिति आत्मा ब्रह्मांड रूपेण पृष्ठबाहु स्थापयामि मा यस्मान् चिन्तयामि मा समस्त रूपेण रूपेण चिन्तयामि पुरुष अहं सत्यं संपर्ये समस्त शरीरे आवाहयामि तत्समति पान रूपेण चिन्तयामि रूपेण सा अकार वस्तु तां पूर्वा सा सत्यं संपर्ये। तत्रादुमां पुरुषां गुरु स्थापयामि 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 ब्रह्म स्थापयामि रुद्र स्थापयामि समस्त देवं स्थापयामि सा चिन्त्यं स्थापयामि ज्ञानाका पूर्वाधा ब्रह्माण्डं स्थापयामि विशेष मंत्र रूपेण सा गुरुवे समस्त ज्ञान चेतना प्राण रुद्र तां पूर्वा ब्रह्मांड रुद्र रुद्र विष्णु सा लक्ष्मी सा गणपति पूर्वा सा चैतन्यं समस्त देव देवादि रूपेण यम कुबेर वरुण मित्र समस्तां विपाद रूपेण स्थापयति पूर्वा तथा तां रुद्रस्य कृतानि गुरु सूक्ष्म रूपेण मम समस्त शरीरे आवाहयामि आदित्य रूपेण तां पूर्ण विशेष मंत्र रूपेण आवाहयामि तां सत्यं संपर्ये। अपना हाथ दोनों आप ऐसे करिए, हथेली आपकी ऊपर की ओर खुली हो और अंगूठा उससे मिला हुआ हो और हाथ बिल्कुल आपके हाथ मेरे तक पहुंचने चाहिए और खींची मेरे तक खींची और सीधे हाथ हो, आंखें आपकी हो, आंखें। अब मैं आपको मूल मंत्र जो इसका जो समस्त ब्रह्मांड शक्ति रूपेण आपके शरीर में समाहित होने का जो मंत्र प्रयोग है, दीक्षा प्रयोग है, वह संपन्न करने जा रहा हूँ। इसलिए आपके हाथ ऊंचे नीचे ले लें, आंख तक आंख बंद नहीं करें और आप कोशिश ये रहे कि आपकी आंख मेरे आंख से टकराती रहे, मेरी आंख को देखती रहे। इस बात का आप ध्यान रखेंगे। ओम पुरुषाम ओम देवोस्मान् पूर्वात् प्राणस्यामि गुरुभिः सहितं देवम् आत्मा नित्यं ब्रह्माण्ड रूपेण तां पूर्व पश्चिम उत्तर दक्षिण तां नैऋत्यं दिक्पाल रूपेण सा यमो सा वरुण कुबेर सा नैऋत्य महाशक्ति रूपेण सा चिन्तयामि पूर्वा ब्रह्मा गति रूपेण स्थापयामि चन्द्र रूपेण स्थापयामि पूर्वा केतु रूपेण स्थापयामि कुबेर रूपेण स्थापयामि मान रूपेण स्थापयामि नेत्र रूपेण स्थापयामि पुरुष रूपेण स्थापयामि आत्म रूपेण स्थापयामि कीर्ति रूपेण स्थापयामि अचिंत्य रूपेण स्थापयामि कीर्ति रूपेण स्थापयामि क्रियमान रूपेण स्थापयामि आरत रूपेण स्थापयामि क्रियमान रूपेण स्थापयामि तद् चिन्त्यं महात्मा प्राण तंत्र द्वारा मंत्रणाम विश्वामित्र अग्निकराल गौतम सा सर्वात्मा सर्वदेव स प्राण स चैतन्य स रूपं स दानं स ज्ञानं स तथात्मानं स चिन्तयामि मम शरीरे मम प्राणे मम देहे स्थापयामि तां चिन्त्यं चिन्त्यं तां दीर्घतां भगवान् कल्याण स्वामी पूर्वातां विद्यायां वाणी प्रातिबोधि तत्रादु अंगं तन्तं मम यन्तं इंद्राणि मृदय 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 जाग्रे जाग्रे गोपे गोता दीप्तं दीप्तं गुरुः वाम वाम पूर्वं वाम पावति पुनः आंखी मुंगे तथा शांति देगा ओम ओम ओंकार रूपेण जिन जिन भाम भ्रीं रोम भैरवी भद्रे भवानी जी ओम अंतन तको तपे अंग रूपेण स्थापयामि आंग रूपेण स्थापयामि एं एं रूपेण स्थापयामि ओम ओम स्थापयामि एं रूपेण स्थापयामि ओम आम स्थापयामि गुरु रूपेण स्थापयामि तथा स्थापयामि तथा गुरु पावति गंगा। नमस्ते करुणे समाधिपूर्वासायामि नमस्ते तीर्थपते अन्यात्र नमस्ते स्मृति पूर्वासायामि तथा संता पूर्वासारूपेण रूपेण तां पूर्वासामिति दुर्गाई भगवानस्य पूर्वासायामि अकालं कायूपेण पश्यामि तथे ज्ञानं दीर्घो पदार्थां तद्यामिना पुरुषं संस्कृति कल्याणं तां कोटि पुनः आपि पुनः तां पूर्वसि तां आपु समोदिवं बम बम पूर्वासां तां देव पूर्वसि माति मूला मूर्ति मुदा मुडान्नि आपन सते यंगरूपेण साधित्यां गंगरूपेण पदंगरूपेण प्रमरूपेण चतुर्यं पुरुष असमं समस्त स्वरूपेण समस्त अक्षरं मातृका मातृ रूपेण रूपेण अथापन सत्य कृतात्मां एका आत्मानं सत्य कृतात्मां सात गर्भ मोसुति पूर्वं सात मूल स्वरूपं चेत स्वरूपं नेत्र स्वरूपं ज्योति स्वरूपं ज्ञान स्वरूपं आत्म स्वरूपं विद्याय अविद्याय स्वरूपं सात विद्याय रूपं कल्याण कल्याण एक स्वरूपं सविद्यां नोते पूर्वाधास्मानं श्रीते कल्याण मम गृहे मम मन्दिरे मम देहे मम स्थाने मम अंगे प्रतिष्ठायां स्थापयामि सात विद्यां सा समस्त देव देवेषु रोम रोमेषु सात विद्यां नोते अस्त्र पूर्वा कल्याण पूर्वा सविद्यामि नोतो प्रत्यां पूर्वा आत्मन कल्याण संविदो सविद्यां नोते पुरुषां संविदि अथा पूर्वो मम समस्त शिष्य रूपेण मम समस्त वृंदावन रूपेण रूपेण अचिंत्य रूपेण सा उपस्थित अनुपस्थित सा साक्षी अगर साक्षी रूपेण संज्ञामि समस्त उदरे अनुपूर्णे सा लोम विलोम रूपेण सा चैतन्य स्वरूपेण आत्मानं विचिन्त्य वदेन्यं सा पूर्वा सा इदमस्मिन् भवति पुरुषां सा सत्यम् इदमस्मिन् कल्याणस्वामिका मम ज्ञानरूपेण मम चैतन्यरूपेण प्राणरूपेण मम विवेकस्मिन् मम समस्त शरीररूपेण मम आत्मस्मिन् ब्रह्माण्डरूपेण त्वां तस्य त्वां प्रतिष्ठापयामि तां चिन्त्यामि तुभ्यं सम्पदे इमस्मिन् भवति पुरुषां सा सन्ति कल्याणस्वामि दीर्घो सा चिन्त्यामि नमस्ते नेत्ररूपेण स्थापयामि चक्षुरूपेण स्थापयामि श्रुतरूपेण स्थापयामि श्रीरूपेण स्थापयामि विमानरूपेण स्थापयामि समस्त ब्रह्मांड ज्ञान विलोकम वदेकं शरीरं सा पूर्वासामि दीर्घं स्थापयामि योगो शांति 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 सामा शांति मम गुरु समस्त शरीर समासं संपदे। माता हाथ प्राण त्वमेव